ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः अध एकविंशतितमोऽध्यायः। विदुर उवाच स्वायम्भुवस्य च मनुर्वंशः परमसम्मदः कथ्यतां भगवन् यत्र मैथुयिनेन धैधिरे प्रजाः प्रियव्रतोत्तानपादौ सुतौ स्वायम्भुवस्य वै यथा धर्मं जुगुपतु सप्तद्वीपवतीं महीम् तस्य वै दुहिता ब्रह्मन् देवहूतीति विश्रुता प्रजापतेरुक्ता कर्दमस्य त्वया नख तस्यां स वै महायोगी युक्तायां योगलक्षणैः ससर्ज कथिता वीर्यं तन्मे शुश्रूषवे वद रुचिर्यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मणः सुतः यथा ससर्ज भूतानि लब्ध्वा भार्यां च मानवीं मैत्रेय उवाच प्रजासृजेदि भगवान् कर्दमो ब्रह्मणोदितः सरस्वत्यां तपस्तेभे सहस्राणां समादश ततः समाधियुक्तेन क्रियायोगेन कर्दमः सम्प्रपेदे हरिं भक्त्या प्रपन्नवरदाशुषम् तावत् प्रसन्नो भगवान् पुष्कराक्षकृते युगे दर्शयामास तं क्षत्त शाब्दं ब्रह्म ददद्विपुः सदं विरजमर्काभं सिदपद्मात्मलस्रजं स्निग्धनीलालकव्राद वक्त्राब्जं विरजोम्बरं किरीटिनं कुण्डलिनं शङ्खचक्रगदाधरं श्वेतोत्पलक्रीड नगं मनस्पर्शमिते क्षणं विन्यस्तचरणाम्भोजम् अंसद्देशे गरुत्तमः दृष्ट्वा केव स्थितं वक्षः श्रियं कौस्तुभकन्दरं जातहर्षोपदन्मूर्ध्ना अक्षितौ लब्धमनोरथः गीर्भिस्त्वभ्यगृणात् प्रीति स्वभावात्मा कृताञ्जलिः ऋषिरुवाच जुष्टं वदाध्या किल सत्वराशे सांसिध्यमक्ष्णो दर्शनानक यदर्शनं जन्मभिरीड्य सद्भिः आशासते योगिनो रूढयोगाः ये मायया ते कदमेधसस्त्वत् पादारविन्दं भवसिन्धुपोतम् उपासते कामलवाय तेषाम् आशीष कामा निरयेऽपि ये स्युः तदा स चाहं परिवोढुकामः समानशीलां गृहमेधधेनुम् उपेयिवान्मूलमशेषमूलं दुराशय कामदुःखाङ्कृपस्य प्रजापतेस्तेव जनाधीश तन्द्यां लोकः किलायं कामहदोऽनुबद्धः अहं च लोकानुगतो वहामि बलिं च शुक्लानिमिषाय तुभ्यं लोकांश्च लोकानुगतान् पशुंश्च हित्वा श्रितास्ते चरणातपत्रं परस्परं त्वद्गुणवादसीधु पीयूषनिर्यापितदेहधर्माः न ते जराक्षभ्रमियारुरेषां त्रयोदशारं त्रिशतं षष्टिपर्व षण्ये मन्यन्त च यत्रिणाभि कराळस्तोतो जगदाचिद्यदावत् एकस्वयं सञ्जगदत्सि सृक्षयां द्वितीययात्मन्न निधियोगमायया सृजस्य दवासि पुनर्ग्रसिष्यसे यथोर्णनाभिर्भगवन् स्वशक्तिभिः नैतद्वदाधीश पदं तवेस्पिदं यन्मायया नस्तनुषे भूतसूक्ष्मम् अनुग्रहायास्त्वभियर्हि मायया लसत्तुलस्यातनुवा विलक्षितः तं त्वानुभूत्यो परदक्रियार्थं स्वमायया वर्तितलोकतन्त्रं नमाम्यभीक्ष्णं नमनीयपाद सरोजमल्पीयसि कामवर्षम् ऋषिरुवाच इत्यव्यलीकं प्रणुदोऽब्जनाभ तमाबभाषे वजसामृतेन सुपर्णपक्षो परिव्रोजमानः प्रेमस्मितोद्वीक्षण विभ्रमद्भुः श्रीभगवानुवाच विदित्वा तव चैत्यं मे पुरैव समयोजितत् यदर्थमात्मनियमैस्त्ववैह
अवाहं समर्चितः न वै जातुमृषैव स्यात् प्रजाध्यक्षमदर्हणं भवद्विदेशौतितरां मयि सङ्गृभिदात्मनां प्रजापतिः सुदः समराणम् अनुर्विख्यातमङ्गलः ब्रह्मावर्तं यो दिवसन् शास्ति सप्तार्णवां महीं सचेह विप्रराजर्षिर्महिष्या शतरूपया आयास्यदि दिदृक्षुस्त्वां परश्वो धर्मकोविदकाम् आत्मजामस्सितापाङ्गीं वयशीलगुणान्वितां मृगयन्तीं पदिं दास्य त्यनुरूपाय ते प्रभो समाहितं ते हृदयं यत्रेमान् परिवत्सरान् सा त्वां ब्रह्मन् नृपवधुः काममाशु भजिष्यति यात आत्मभृदं वीर्यं नवधा प्रसविष्यति वीर्ये त्वदीये ऋषय आधास्यन्त्यञ्जसात्मनः त्वं च सम्यगनुष्ठाय निदेशं म उषत्तमः मयि तीर्तिकृदाशेष क्रियार्थो मां प्रपश्यसे कृत्वा दयां च जीवेषु दत्त्वा च भवमात्मवान् मय्यात्मानं सहजगद् द्रक्ष्यस्यात्मनि चापि मां सहाहं स्वां शकलयां त्वद्वीर्येण महामुने तव क्षेत्रे देवहूत्यां प्रणेष्ये तत्त्वसंहितां मैत्रेय उवाच एवं तमनुभाष्याथ भगवान् प्रत्यगक्षजः जगामबिन्दुसरस्य सरस्वत्या परिश्रितात् निरीक्षतस्तस्य ययावशेष सिद्धेश्वराभिष्टुदसिद्धमार्गः आकर्णयन् पत्ररथेन्द्रपक्षै उच्चारितं स्तोममुदीर्णरसाम अधः सम्प्रस्थिते शुक्ले कर्दमो भगवान् ऋषिः आस्मे स्म बिन्दुसरसि तं कालं प्रतिपालयन् मनुस्यन्दनमास्थाय शातकौपरिच्छदम् आरोप्य स्वां दुहितरं सभार्यपर्यडन्महीं तस्मिन् सुधन्वनन्नहि भगवान् यत्समादिशद् उपायादाश्रमपदं मुने शान्तव्रतस्य तत् यस्मिन् भगवतो नेत्रान् अन्यपदन्न शुबिन्दवः कृपया सम्बरे तस्य प्रपन्नेऽर्पितया भृशं तद्वै बिन्दुसरो नाम सरस्वत्या परिप्लुतं पुण्यं शिवामृतं जलं महर्षिगणसेवितं पुण्यद्रुमलताजालैः कूजत्पुण्यमृगद्विजैः सर्वर्तुफलपुष्पाढ्यं वनराजिश्रियान्वितं मत्तद्विजगणैर्कुष्टं मत्तभ्रमरविभ्रमं मत्तबहिर्नडानोप माह्वयन्मत्तकोकिलं कदम्बचम्बकाशोक करञ्जबकुलासनैः कुन्दमन्दारकुडजैः चूतपोतैरलङ्कृतं कारन्दवैपल्प्लवरैर्हंसैः कुरर्रैर्जलकुक्कुडैः सारसैश्चक्रवाकैश्च चकोरैर्वल्गुकूजितं तथैव हरिणैः क्रोडैः श्वाद्विग्धगभयकुञ्जरैः गोबुच्चैर्हरिभिर्मर्कैर्न कुलैर्नाभिभिर्वृतं प्रविश्यत तीर्थवरम् आदिराजसहात्मजः ददर्श मुनिमासीनं तस्मिन् हुततुहासनं विद्योतमानं वपुषा तपस्युग्रयुजाचिरं नादिक्षामं भगवतः स्निग्धापाङ्गावलोकनाद् तद्वाकृतामृतकला पीयूषा श्रवणेन च प्रांशुं पद्मफलासाक्षं जडिलं क्षीरवाससम् उपसंश्रित्य मलिनं यदार्हणसंस्कृतम् अधोडजपमुयापादं नृदेवं प्रणदं पुरः सवर्यया पर्यगृह्णात् प्रतिनन्द्यानुरूपया गृहीतार्णहणमासीनं संयदं प्रीणयन् मुनिः स्मरन् भगवदादेशम् इत्याहश्लक्ष्णया गिरां नूनं चङ्क्रमणं देव सदां संरक्षणाय ते वधाय च सतां यस्त्वं हरे शक्तिर्हि पालिनीं योर्केन्द्वन्द्रीन्द्रवायूनां यमधर्मप्रचेतसां
रूपाणि स्थान आधस्ते तस्मै शुक्लाय ते नमः न यदा रथमास्थाय जैत्रं मणिगणार्पितं विस्फूर्जच्छन्दकोदण्डो रथेन त्रासयन्नखान् स्वसैन्यचरणक्षुणं वेपयन्मण्डलं भुवः विकर्षन् बृहतीं सेनां पर्यडस्य संशुमानिव तदैव सेदवः सर्वे वर्णाश्रमनिबन्धनाः भगभद्रच्चिदा राजन् भिन्त्येरन्वदबदस्युभिः अधर्मश्च समेधेद लोलुपैर्व्यक्कुशङ्क्यनभिः शयाने त्वयि लोकोऽयं दस्युग्रस्तो विनक्ष्यति अधाभिपृच्छे त्वां वीर यदर्थं त्वमिहागतः तद्वयं निर्व्यलीकेन प्रतिपाद्यामहे हृदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे एकविंशतितमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते।